वेल्कम् टु दैवास् दैविकम् अष्टादशशक्तिपीठस्तोत्रं लङ्कायां शाङ्करी देवी कामाक्षी काञ्चिकापुरे प्रद्युम्ने शृङ्खलादेवी चामुण्डी क्रौञ्चपट्टने अलम्पुरे जोगुलाम्बा श्रीशैले प्रमराम्बिका कोलहापुरे महालक्ष्मी मुहूर्ये एक वीरा उज्जयिन्या महाकाली पीटिकायां पुरुहूतिका ओढ्यायां गिरिजा देवी माणिक्या दक्षवाटिके हरिक्षेत्रे कामरूपा प्रयागे माधवेश्वरी ज्वालायां वैष्णवी देवी घया मांगल्य गौरिका वाराडस्यां विशालाक्षी काश्मीरेषु सरस्वती अष्टादशसु पीठानि योगिनामपि दुर्लभं सन्ध्याकाले पटे नित्यं सर्वशत्रुविनाशनम् सर्वरोगहरं दिव्यं सर्वसम्पत्करं शुभम् इति श्री अष्टादशशक्तिपीठस्तोत्रं समर्पयामि